ॐ मा नो भद्राकुतवो यन्तु विश्वतो दब्दसो परिता देवानो यथा सद्विद हृदे असन्न रक्षितारो दिवे दिवे देवानां भद्रा सुमतीरुजूयतां देवानां ॐ रतिरभिनो निवर्ततां देवानां सख्यमुपुषेदिमा भव्यं देवान् आयु प्रतिरन्तु जीवसे तान् पूर्वया निविदाुमहे वयं भगं मित्रामदितिं दक्षमश्रिधम् हर्यमणं वरुणो सोमश्विना सरस्वतीना सुभगामयस्करत् तन्नो वातो मयोभु वा तु भेषजं तन्मातापृथ्वी तत्पिता ध्यो तद्ग्रावाणासोमसुतो मयोभुवस्तदस्विना सुनुतं घृष्णयायुवं तमिशानं जगतस्तस्तुषस्पतिं धियञ्जिन्वमवसे हुमहे वयम् कुशानो यदा वेदसामसदरुधे रक्षिता पायुरदब्धः स्वस्ति स्वस्ति न इन्द्रो वृदश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति न स्ताक्षर्यो स्वस्ति नो बृहस्वतिर्दधातुः पृषदस्वामरुता पुष्णीमातरा शुभं यावानो विदथेषु जग्मया अग्निर्जिहामनवासुरचक्षसो विश्विनदेवावसागमन्यः भद्रं कर्णेभिः शृणुमाय देवा भद्रं पश्येमाक्षभिर्यजत्रा ॐ सस्तनु भिर्वशे मही देवहितं यदायुः तमिन्नु शरदोवन्ति देवा यत्र न शक्राजरसं तनुनामम् पुत्रसो यत्रापितरो भवन्ति मानो मद्यारिशतायुर्गन्तुः अदितिर्घ्योरादितिरन्तरिक्षमदितिर्माता स पिता स पुत्रा विश्वेदेवादिति पञ्च जना ॐ ध्यो शान्तिरन्तरिक्ष ॐ शान्तिपृथ्वी शान्तिरापहा शान्तिरोषधय शान्तिर्वनस्पतयः शान्तिर्विश्वेदेवा शान्तिर्रह्म शान्ति सर्वं ॐ शान्ति शान्तिरेव शान्ति शमा शान्तिरेधि यतो यता सन्यसि ततो न अभयं कुरुः चन्न कुरु प्रजाभ्यो भयं न पशुभ्यः सुशान्तिर्भवतु श्रीमन्महागणाधिपतये नमः लक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणीहिरण्यगर्भाभ्यां नमः शचिपुरन्दराभ्यां नमः मातापितृचरणकमलेभ्यो नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवताभ्यो नमः वास्तुदेवताभ्यो नमः स्थानदेवताभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः विश्वेशं माधवं धुण्डिं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गङ्गां भवानीमणिकर्णिकां वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सम्मुखश्चैकदन्तश्च कपिलो गजकर्णकाः लम्बोदरश्च विकटो विघ्ननाशो विनायका धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननाः द्वादशैतानि नामानि यापटे चृणुयादपीः विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे संकटे चैव विघ्नस्तस्य न जायते शुक्लाम्बरधरं देवं शशीवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्धार्थं पूजितो सुरासुरे सर्वविघ्नहरस्तस्मै गणाधीपतये नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु सर्वदा सर्वकार्येषु नास्ति तेषामङ्गलम् एषा हृदयस्थो भगवान् मङ्गलायतनो हरिः तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपदे तेऽङ्घ्रियुगं स्मरामि लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयाः येषामिन्दी वरश्यामो हृदयस्थो जनार्दनाः यत्र योगेश्वरः कृष्णो यत्र प्रार्थोर्धनुर्धराः यत्र श्रीरिविजयो भूति ध्रुवा नितिर्मतिर्ममः अनन्यान् चिन्तयन्तो माम् ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् स्मृते सकलकल्याणं भाजनं यत्र जायते पुरुषं तमजं नित्यं ग्रजामि शरणं हरिं सर्वेष्वारम्भकार्येषु त्र्यस्ति भुवनेश्वराः देवादिशन्तु नासिद्धिं ब्रह्मोषानजनार्दनाः ॐ गणानां त्वां ॐ हवामहे प्रियाणां त्वां प्रियपति ओं हवामहे निधीनां त्वां निधिपति हवामहे वसो मम अहमजानि गर्भधमा त्वमजासि गर्भधम् हें हि हेरम्बमहेशपुत्रसमस्तभिघ्नोघविनाश माङ्गल्यपूजा प्रथमप्रधानगुहाणपूजा भगवान् नमोऽस्तु ते ॐ भूर्भुः स्वहा सिद्धिबुद्धिसहिताय गणपतये नमः गणपतीमावाहयामि पूजयामि च ॐ गण् गन गणपतये नमः आपल्या समर्पण मराठी चॅनलचा व्हिडिओ आवडल्यास लाईक सबस्क्राईब व शेअर करायला विसरू नका व नवीन व्हिडिओसाठी बेल ऐकून प्रेस करा धन्यवाद